नमस्कारः। मणिका इति संस्कृत अभ्यास पुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अधुना वयं चतुर्दश अभ्यासस्य द्वितीयं भागं पठामः। अस्मिन् पाठे वयं पञ्चमी विभक्तेः विषये पठामः। चित्रं पश्यन्तु। मूषकः अस्ति, बिडालः च अस्ति। मूषकः बिडालात् बिभेति, बिभेति अर्थात् भयं प्राप्नोति। वाक्ये कस्मिन् पदे पञ्चमी विभक्तिः अस्ति? बिडालात् इति पदे पञ्चमी विभक्तिः अस्ति। किमर्थम् अत्र पञ्चमी विभक्तिः अस्ति? अत्र एकः नियमः मनसि स्थापनीयः। यस्मात् बिभेति तत्र पञ्चमी विभक्तिः भवति। मूषकः कस्मात् बिभेति? मूषकः बिडालात् बिभेति। बिडालस्य सकाशात् मूषकः भीतिं प्राप्नोति, अतः एव बिडालात् इति पञ्चमी विभक्तेः प्रयोगं कुर्मः। अधुना अहं प्रश्नान् पृच्छामि, उत्तराणि वक्तव्यानि। मूषकः बिडालात् बिभेति इति तु ज्ञातम्, परन्तु बिडालः कस्मात् बिभेति? बिडालः कुक्कुरात् बिभेति। कुक्कुरः कस्मात् बिभेति? कुक्कुरः वृकात् बिभेति। वृकः कस्मात् बिभेति? वृकः सिंहात् बिभेति। सिंहः कस्मात् बिभेति? सिंहः आखेटकात् बिभेति। आखेटकः कस्मात् बिभेति? आखेटकः सर्पात् बिभेति। सर्पः कस्मात् बिभेति? सर्पः वैनतेयात् बिभेति। वैनतेयः कस्मात् बिभेति? वैनतेयः विष्णोः बिभेति। एवं प्रकारेण सर्वत्र वयं दृष्टवन्तः यत् यस्मात् बिभेति तत्र पञ्चमी विभक्तिः भवति। चिन्तयन्तु, अद्य शुक्रवासरः अस्ति। शुक्रवासरात् पूर्वः कः वासरः भवति? शुक्रवासरात् पूर्वः गुरुवासरः भवति। वाक्ये शुक्रवासरात् इति पदे पञ्चमी विभक्तिः अस्ति। अत्र किमर्थं पञ्चमी विभक्तिः अस्ति इति विचारयामः। पूर्व इति शब्दस्य योगे पञ्चमी विभक्तिः भवति, अतः एव शुक्रवासरात् इति पञ्चमी विभक्तिः अस्ति। एवमेव परः इति शब्दस्य योगे अपि पञ्चमी विभक्तिः भवति, यथा शुक्रवासरात् परः शनिवासरः भवति। अस्मिन् वाक्ये अपि परः इति शब्दः अस्ति, अतः शुक्रवासरात् इति पञ्चमी विभक्तिः अस्ति। किं भवन्तः द्वादशानां मासानां नामानि जानन्ति? यदि जानन्ति तर्हि क्रमेण लिखन्तु। प्रथमः चैत्रः, द्वितीयः वैशाखः, तृतीयः ज्येष्ठः, चतुर्थः आषाढः, पञ्चमः श्रावणः, षष्ठः भाद्रपदः, सप्तमः आश्विनः, अष्टमः कार्तिकः, नवमः मार्गशीर्षः, दशमः पौषः, एकादशः माघः, द्वादशः च फाल्गुनः भवति। अधुना एतान् मासान् मनसि स्थापयित्वा
रिक्तस्थानानां पूर्तिं कुर्वन्तु। तत्र प्रथमः अस्ति चैत्रः पूर्वः। चिन्तयन्तु, चैत्रः कस्मात् पूर्वः भवति? चैत्रः वैशाखात् पूर्वः भवति। अतः रिक्तस्थानि वैशाखात् इति पदं पूरयामः। अग्रे अस्ति वैशाखः परः। अत्र रिक्तस्थानि चैत्रात् इति पदं पूरयामः। वैशाखः चैत्रात् परः इति वाक्यं भवति। अग्रिमम् अस्ति ज्येष्ठः पूर्वः, आषाढः परः। मासानां क्रमं पश्यन्तु। ज्येष्ठमासः कस्मात् पूर्वः अस्ति? आषाढात् पूर्वः अस्ति। अतः प्रथमे रिक्तस्थानि आषाढात् इति पदं पूरयामः। पुनः पश्यन्तु, आषाढमासः कस्मात् परः अस्ति? आषाढः ज्येष्ठात् परः अस्ति। अतः द्वितीये रिक्तस्थानि ज्येष्ठात् इति पदं पूरयामः। वाक्यम् एवं भवति, ज्येष्ठः आषाढात् पूर्वः, आषाढः ज्येष्ठात् परः इति। अग्रिमं रिक्तस्थानं पूरयन्तु, श्रावणः पूर्वः, भाद्रपदः परः। प्रथमे रिक्तस्थानि भाद्रपदात् इति, द्वितीये रिक्तस्थाने च श्रावणात् इति पूरयामः। वाक्यम् एवं भवति, श्रावणः भाद्रपदात् पूर्वः, भाद्रपदः श्रावणात् परः भवति। अग्रे अस्ति आश्विनः पूर्वः, कार्तिकः परः। आश्विनः कार्तिकात् पूर्वः भवति। अतः प्रथमे रिक्तस्थानि कार्तिकात् इति पूरयामः। कार्तिकः आश्विनात् परः भवति। अतः द्वितीये रिक्तस्थानि आश्विनात् इति पूरयामः। वाक्यम् एवं भवति, आश्विनः कार्तिकात् पूर्वः, कार्तिकः आश्विनात् परः भवति। अग्रे अस्ति मार्गशीर्षः पूर्वः, पौषः परः। प्रथमे रिक्तस्थानि पौषात्, द्वितीये रिक्तस्थाने च मार्गशीर्षात् इति पदं पूरयामः। वाक्यं भवति, मार्गशीर्षः पौषात् पूर्वः, पौषः मार्गशीर्षात् परः भवति इति। अन्ते अस्ति माघः पूर्वः, फाल्गुनः परः। प्रथमे रिक्तस्थानि फाल्गुनात्, द्वितीये रिक्तस्थाने च माघात् इति पदं पूरयामः। वाक्यं भवति, माघः फाल्गुनात् पूर्वः, फाल्गुनः माघात् परः भवति इति। उपरिलिखितेषु वाक्येषु वयं सर्वत्र दृष्टवन्तः यत् पूर्वः परः इति शब्दद्वयस्य योगः अस्ति। अतः सर्वत्र पञ्चमीविभक्तेः प्रयोगः कृतः अस्ति। अधुना यस्मात् आरभ्यते तत्रापि पञ्चमीविभक्तिः भवति इति पठिष्यामः। ऋतवः कति भवन्ति इति वयं जानीमः। ऋतवः षड् भवन्ति, यथा वर्षाऋतुः, शरदृतुः, शिशिरऋतुः, हेमन्तऋतुः, वसन्तऋतुः, ग्रीष्मऋतुः च। मासद्वयस्य एकः ऋतुः भवति, यथा
आषाढात् आरभ्य श्रावण पर्यन्तं वर्षा ऋतुः भवति। अत्र कस्मात् मासात् वर्षा ऋतोः आरम्भः भवति? आषाढात् आरभ्य वर्षा ऋतुः भवति। कदा पर्यन्तं भवति? श्रावण पर्यन्तं भवति। आषाढः इति मासात् आरभ्य वर्षा ऋतोः आरम्भः भवति। अतः एव आषाढात् इति पञ्चमी विभक्तेः प्रयोगः भवति। अधुना भवन्तः वदन्तु, कदा आरभ्य कदा पर्यन्तं कः ऋतुः भवति? अस्तु, भवतां किञ्चित् साहाय्यम् अहं करोमि। भवन्तः अधोलिखितानां रिक्तस्थानानां पूर्तिं कुर्वन्तु। भाद्रपदात् आश्विन शरद् ऋतुः भवति। अत्र रिक्तस्थानयोः किं किं पूरयामः? आरभ्य पर्यन्तम् इति च पूरयामः। वाक्यम् एवं भवति, भाद्रपदात् आरभ्य आश्विनपर्यन्तं शरद् ऋतुः भवति। अग्रे अस्ति कार्तिकात् मार्गशीर्ष शिशिर ऋतुः भवति। अत्रापि रिक्तस्थानयोः आरभ्य पर्यन्तम् इति च पूरयामः। वाक्यम् एवं भवति, कार्तिकात् आरभ्य मार्गशीर्षपर्यन्तं शिशिर ऋतुः भवति। कार्तिकमासात् आरम्भः भवति, अतः एव कार्तिकात् इति पञ्चमी विभक्तेः प्रयोगः क्रियते। अग्रिमम् अस्ति पौषात् माघ हेमन्त ऋतुः भवति। प्रथमे रिक्तस्थाने आरभ्य द्वितीये च पर्यन्तम् इति पूरयामः। वाक्यम् एवं भवति, पौषात् आरभ्य माघपर्यन्तं हेमन्त ऋतुः भवति। पौषमासात् आरम्भः भवति, अतः एव पौषात् इति पञ्चमी विभक्तेः प्रयोगः क्रियते। अग्रे अस्ति फाल्गुनात् चैत्र वसन्त ऋतुः भवति। अधुना स्वयमेव वाक्यस्य पूर्तिं कुर्वन्तु। फाल्गुनात् आरभ्य चैत्रपर्यन्तं वसन्त ऋतुः भवति। फाल्गुनमासात् आरम्भः भवति, अतः एव फाल्गुनात् इति पञ्चमी विभक्तेः प्रयोगः क्रियते। अन्ते अस्ति वैशाखात् ज्येष्ठ ग्रीष्म ऋतुः भवति। वैशाखात् आरभ्य ज्येष्ठपर्यन्तं ग्रीष्म ऋतुः भवति इति वाक्यं भवति। एवं प्रकारेण सर्वत्र वयं दृष्टवन्तः यत् यस्मात् आरम्भः भवति तत्र सर्वत्र पञ्चमी विभक्तेः प्रयोगः कृतः अस्ति। कानिचन वाक्यानि इतोपि पश्यन्तु, काश्मीरात् आरभ्य कन्याकुमारीपर्यन्तं भारतदेशः अस्ति। नगरात् आरभ्य ग्रामपर्यन्तं विद्युत् अस्ति। कूपात् आरभ्य गृहपर्यन्तं विस्तृतः मार्गः अस्ति। एतादृशेषु वाक्येषु अपि यस्मात् आरम्भः भवति तत्र सर्वत्र पञ्चमी विभक्तिः भवति। अधोलिखितम् उपदेशवाक्यं पठन्तु। स्वाध्यायात् न प्रमदितव्यम्। वाक्ये स्वाध्यायात् इति पञ्चमी विभक्तिः अस्ति। किमर्थम् अत्र पञ्चमी विभक्तिः अस्ति इति पश्यामः। यदा प्र इति उपसर्गपूर्वकस्य मद् इति धातोः योगः भवति
तदा अपि पञ्चमी विभक्तेः प्रयोगः क्रियते। यथा प्रस्तुतवाक्ये प्रमदितव्यम् इति पदे प्र उपसर्गः मद् धातुः च अस्ति, अतः एव स्वाध्यायात् इति पदे पञ्चमी विभक्तिः अस्ति। अधुना अधोलिखितानि रिक्तस्थानानि पूरयन्तु। यत्पदं रिक्तस्थाने पूरणीयं तत् कोष्ठके अस्ति। भवन्तः समुचितरूपेण विभक्तिपरिवर्तनं कृत्वा रिक्तस्थाने पूरयन्तु। प्रथमं वाक्यम् अस्ति न प्रमदितव्यम्। कोष्ठके किं पदम् अस्ति? परोपकारः इति पदं कोष्ठके अस्ति। किं परोपकारः इति पदं रिक्तस्थाने पूरयामः वा? न, परोपकारः इति पदं न। तर्हि किं पदं पूरयामः? परोपकारात् इति पदं रिक्तस्थाने पूरयामः। किमर्थं परोपकारात् इत्येव पदं पूरणीयम्? परोपकारः इति पदं पूरयितुं न शक्यते वा? न पूरयितुं शक्यते, यतः परोपकारात् इति पदे पञ्चमी विभक्तिः अस्ति। परोपकारः इत्यत्र तु प्रथमा विभक्तिः एव अस्ति। प्र मद् इति अनयोः योगे पञ्चमी विभक्तिः भवति इति उक्तं खलु, अतः परोपकारात् इति पदमेव रिक्तस्थाने पूरयामः। वाक्यम् एवं भवति परोपकारात् न प्रमदितव्यम् इति। द्वितीयम् अस्ति न प्रमदितव्यम्। कोष्ठके योगाभ्यासः इति पदम् अस्ति, अतः वाक्यम् एवं भवति योगाभ्यासात् न प्रमदितव्यम्। तृतीयम् अस्ति न प्रमदितव्यम्। कोष्ठके प्रातः जागरणम् इति अस्ति, अतः वाक्यम् एवं भवति प्रातः जागरणात् न प्रमदितव्यम् इति। चतुर्थम् अस्ति न प्रमदितव्यम्। कोष्ठके पितृसेवा इति पदम् अस्ति, अतः वाक्यम् एवं भवति पितृसेवायाः न प्रमदितव्यम्। पितृसेवा इति पदं स्त्रीलिङ्गे अस्ति, अतः तस्य पञ्चमी एकवचने पितृसेवायाः इति पदं भवति। अन्तिमम् अस्ति न प्रमदितव्यम्। देवकार्याणि इति पदं बहुवचने अस्ति, अतः रिक्तस्थाने अपि पञ्चमी विभक्तेः बहुवचनस्य एव पदम् अपेक्षितम् अस्ति। वाक्यम् एवं भवति देवकार्येभ्यः न प्रमदितव्यम् इति। मित्राणि, एतावता वयं केषाञ्चित् विशिष्टानां शब्दानां योगे पञ्चमी विभक्तेः विषये पठितवन्तः। चतुर्दश अभ्यासस्य द्वितीयः भागः अत्र समाप्तः भवति। मिलामः अग्रिमे भागे। धन्यवादः।